सुन्दरकाण्डप्रथमसर्गः पार्ट् टु सनानाकुसुमकीर्णः कपिः साङ्कुरकोरकैः तैरिव पर्वतः विवेकास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवसीर्यन्तसलिले निवृत्ता सुहृदो यथा लघुत्वेनोपपन्नं तत् विचित्रं सागरे पतत् द्रुमानां विविधं पुष्पं कपिवायुसमीरितं ताराचितमिवाकाशं प्रबभौ समहार्णवः पुष्पौघेणानुबद्धेण नानावर्णेन वानरः बभौ मेघैवाकाशे विद्युद्गनविभूषितः तस्य वेगसमाधूतैः पुष्पैस्तोऽयमदृश्यताम् ताराभिरभिरामाभिः उदिताभिरिवाम्बरं तस्याम्बरगतौ बाहु ददृशते प्रसारितौ पर्वताग्रात् विनिष्क्रान्तौ पञ्चास्याविवपन्नगौ पिबन्निवबभौ चापि सोर्मिमालं महार्णवं पिपासुरिव चाकाशं ददृशे समःकपिः तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयनेऽविप्रकाशेते पर्वतस्ताविवानलौ पिङ्गे पिङ्गाक्षमुख्यस्या बृहती परिमण्डले चक्षुषीसंप्रकाशेते चन्द्रसूर्याविबोदितौ मुखं नासिकया तस्या प्रयाताम्रमाबभौ सन्ध्यया समभिस्पृष्टं यथा तत्सूर्यमण्डलं लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज महान् सुक्लदंष्ट्रोऽनिलात्मजहा व्यरोचतमःप्राज्ञः परिवेशीव स्पिक्ते स्विक्ते सेनाभिताम्रेणा रराजसमहाकपिः महतादारितेनवा गिरिप्रैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तरगतो वायुः जीमूत इव गर्जति खेयधा निपतत्युल्का ह्युत्तरान्ताद्विनिस्फृता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः पतत्पतङ्गसङ्कासो ्यायतस्सुशुभे कपिः प्रवृत्तैव मातङ्गः कक्षया बध्यमानया उपरिष्टाच्छरीरेण छायया चावगाढया सागरे मारुताविष्टा नौरिवासी तदा कपिः यं यं देशं समुद्रस्य जगामसमहाकपिः ससतस्योरुवेगेन सोन्मादैव लक्ष्यते सागरस्योर्मिजालानाम् उरसाशैलवनाम्बकम् अभिज्ञंस्तु महावेगः उप्लुवे समहाकपिः कपिवातश्च बलवान् मेघवातश्च निःसृतः सागरं भीमनिर्घोशं कम्पयामासतुर्भृशं विकर्षन् नूर्मिजालानि बृहं तिलवनाम्भसि पुप्लुवे कपि शर्धूलो विकिरन्निवरोदसी मेरुमन्दरसङ्कासन् उद्धतान्सुमहार्णवे अतिक्रामन्महागः तरङ्गान् गणयन्निवा तस्य वेगसमुद्धूतम् जलं सजलदं तदा अम्बरस्तम् विबप्राजा शारदाभ्रमिवातम् तिमिनक्रजुषाः कूर्मा दृश्यन्ते विवृतास्तदा वस्त्रापकर्षणेनेवा शरीराणि शरीरिणां प्लवमानं समीक्ष्यथा भुजङ्गासागरालयः व्योम्नितं कपिशर्दूलं सुपर्न इति मेनिरे दशयोजनविस्तीर्णा त्रिंशद्योजनमायता छाया वानरसिंहस्य जले चारुतरा श्वेता श्वेताप्रगनराजी वायुपुत्रानुगामिनी तस्य सा सुशुभे छाया सुसुभे सुशुभे समहातेजा महाका वायुमार्गे निरालम्बे पक्षवानिव वा पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृतैवार्णवः आपाते पक्षिसङ्घानाम् पक्षिराजैव व्रजन् हनुमान्मेघजालानि प्रकर्षन् मारुतो यथा पाण्डुरारुणवर्णानि नीलमाञ्जिष्टकानि च कपिनाकृष्यमाणानि महाभ्राणि च कासिरे प्रविसन्न प्रजालानि निष्पतं पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते प्लवमानं तु तं दृष्ट्वा प्लवङ्गम् त्वरितं तदा ववर्षुः पुष्पवर्षाणि देवगन्धर्वदानवाः पनहितं सूर्यः प्लवम् तं वानरोत्तमम् सिषेवे च तदा वायु रामकार्यार्थसिद्धये ऋषयस्तुष्टु प्लवमानं प्लवमानम् विहायसा जगुश्च देवगन्धर्वाः प्रशंसन्तौ महौजसं नागाश्चतुष्टु उर्यक्षा रक्षांसि विबुदाः प्रेक्ष्य सर्वे कपिवरम् सहसा विगतक्लमम् तस्मिन् प्लवगशार्धूले प्लवमाने हनूमती इक्ष्वाकुकुलमानार्थी चिन्तयामाससागरः साहाय्यम् वानरेन्द्रस्य यदि नाहम् हनुमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुनाथेन सगरेण विवर्तितः इक्ष्वाकुसचिवश्चायम् नावसीदितुमर्हति तथा मया विधातव्यम् विश्रमेत यथा कपिः शेषं च मयि विश्रान्तः सुखे इति कृत्वा मतिम् सात्वीम् समुद्रच्छन्नमम्भसि हिरण्यनाभं मैनाकम् उवाच गिरिसत्तमं। त्वमिहासुरसङ्घानाम् पातालतलवासिनाम् देवराज्ञा गिरिश्रेष्टा परिखसन्निवेशितः त्वमेषाम् जातवीर्याणाम् पुनरेवोत्पत्तिक्षताम् पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगूर्ध्वमदश्चैव मम हिक्ष्वा कवः पूज्याः परम् पूज्यतमास्तवा कुरु सा चिव्यमस्माकम् ननः कार्यमतिक्रमेत् कर्तव्यमकृतं कार्यं सताम् मन्युमिदीरयेत् सनिलादूर्ध्वमुत्तिष्ठा तिष्ठ त्वे च कपिस्त्वयि अस्माकमधितस्तस्य पूजश्च प्लवतां वरः चामीकरमहानाभा देवगन्धर्वसेविता हनुमां त्वयि विश्रान्तः ततः शेषम् गमिष्यति स एष कपि शर्दूलः त्वामुपर्येति वीर्यवान् काकुस्त ्यादृशंस्यम् च मैथिल्यांश्च विवासनम् श्रवम् च प्लवगेन्द्रस्य समीक्ष्योत्तातुमर्हसि हिरण्यनाभो मैनाको निसंयलवनाम्भसः उत्पपातजलात् तूर्णम् महाद्रुमलतायुतः ससागरजलम् भित्त्वा बभूवाप्युत्थितस्तदा यथा जलधरं भित्त्वा दीप्तरस्मीर्दिवाकरः स महात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामासशृङ्गाणि सागरेण नियोजितः शतकुम्भनिबःश्रृङ्गैः सकिन्नरमहोरकैः आदित्योदयसङ्काशैः आलिकद्भिरिवाम्बरम् तत्तजाम्बूनदः श्रृङ्गैः पर्वतस्य समुत्थितैः आकाशं सस्रसङ्काशम् अभवत्काञ्चनप्रभम् जातरूपमयैः शृङ्गैः ्राजमानैस्त्वयम् प्रभैः आदित्यशतसङ्कासः सोभवद्गिरिसप्तमः तमुत्तितमसङ्गेन हनुमानग्रतस्थितम् मध्ये लवनतो यस्य विज्ञोऽयमिति निश्चितः सतमुच्छ्रितमत्यर्थम् महावेगो महाकपिः पुरसा पातयामासा जीमूतमिव मारुतः स तथा पातितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य कपेर्वेगम् जहर्षचननं दचा तमाकाशगतं वीरम् आकाशे समुपस्थितः प्रीतो हृष्टमनावाक्यम् अप्रवीत्पर्वतः कपिम् मानुषम् धारयन् रूपम् आत्मनसिकरे स्थितः दुष्करम् कृतवान् कर्म त्वमिदम् वानरोत्तमा, निपत्य मम श्रृङ्गेषु विश्रमस्व यथासुकम् राघवस्य कुले जातैः उदधिः परिवर्तितः स त्वाम् रामहिते युक्तम् प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यम् एष धर्मः सनातनः रयम् त्वत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदितः तिष्ठत्वम् कपिशार्तूला मयि विश्रम्य गम्यताम् योजनानाम् शतम् चापि कपिरेशखमाप्लुतः तव सानुषु विश्रान्तः प्रक्रमता तदिदम् गन्धवत्स्वादु बहु तदा हरिश्रेष्ठा विश्रान्तोऽनुगमिष्यसि अस्माकमपि सम्बन्धः कपि मुख्यत्वयास्ति वै प्रख्यातः त्रिषु महागुणपरिग्रहः वेगवन्तः प्लवं तोये गामारुतात्मजा, तेषाम् मुख्यतमं मन्ये त्वामहं कपिकुञ्जरा अतिदि किल पूजार्हः प्राकृतोऽपि विजानता धर्मम् जिज्ञासमानेन पुनस्त्वादृशो म् हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्त वेगेन शत्रुसः कपिकुञ्जरा पूजिते त्वयि धर्मज्ञा पूजाम् प्राप्नोति मारुतः तस्मात् त्वम् पूजनीयो मे श्रृणु चाप्यत्र कारणम् ता युगे ताता पर्वतः पक्षिणो भवन् ता, ता, ता हि जग्मूर्तिसर्वा गरुडानिलवेगिनः ततस्तेषु प्रयातेषु देवसङ्घासहर्षिभिः भूतानि च भयम् जग्मुः तेषां पतनशङ्कयाम् ततः कृत् क्षः पर्वतानाम् शतक्रतुः पक्षांश्चिश्छेदवज्रेण तत्र तत्र सहस्रसहाम् समामुपागतः कृद्ध वज्रमुद्यम् यदेवराट् तव तेऽहम् सहसा क्षिप्तः स्वसनेन महात्मना अस्मिन् लवनतो ये च प्रक्षिप्तः प्रवगोत्तमा गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः तव तेऽहम् मानयामि त्वाम् मन्यो हि मम मारुता त्वया मेह्येष सम्बन्धः कपि मुख्यमहागुणः तस्मिन्नेवम् गते कार्ये सागरस्य ममैव च प्रीतिम् प्रीतमनः कर्तुं त्वमर्हसि महाकपे श्रीराम राम रामे रमे रामे मनोरमे सहस्रनामतत्तुल्यम् సుందరకాండ అధ్యాయం వన్ పార్ట్ త్రీని రేపు అప్లోడ్ చేస్తాం